ॐ श्री सरस्वती स्तोत्रम् याज्ञवल्क्य उवाच। ॐ कृपां कुरु जगन्मातर्मामेवं हततेजसं गुरुशापात् स्मृतिभ्रष्टं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां देहि च देवते प्रतिष्ठां कवितां देहि शाक्तं शिष्यप्रबोधिकां ग्रन्थनिर्मितिशक्तिं च सस्सिच्छं सुप्रतिष्ठितं प्रतिभां सत्सभायां च विचारक्षमतां शुभां लुप्तां सर्वां देववसान् नवं कुरु पुनः पुनः यथाङ्कुरं जनयति भगवान् योगमायया ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्यै वाण्यै नमो नमः। यया विना जगत्सर्वं शश्वज्जीवनमृतं सदा ज्ञानाधिदेवी या तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागाधिष्ठात्रिदेवी या तस्यै वाण्यै नमो नमः। हेमचन्दनकुन्देन्दुकुमुदाम्भोजसन्निभा वर्णाधिदेवी या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सद्भिर्भारत्यै ते नमो नमः। यया विनात्र संख्याकृत्संख्यां कर्तुं न शक्नुते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपा या देवी व्याख्याधिष्ठात्रिदेवता ब्रह्मसिद्धान्तरूपा या तस्यै देव्यै नमो नमः। स्मृतिशक्तिर्ज्ञानशक्तिर्बुद्धिशक्तिस्वरूपिणी प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं पप्रक्षयत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा जगाम भगवानात्मा श्रीकृष्ण ईश्वरः उवाच स च तं स्तौहि वाणीमिति प्रजापते स च तुष्टाव तां ब्रह्मा चाज्ञया परमात्मनः चकार तत्प्रसादेन तदा सिद्धान्तमुत्तमं यदाप्यनन्तं पप्रक्ष ज्ञानमेकं वसुन्धरा बभूव मुकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा त्वां च स तुष्टाव सन्त्रस्तः कश्यपाज्ञयः ततश्चकार सिद्धान्तं निर्मलं भ्रमभञ्जनं व्यासः पुराणसूत्रं च पप्रक्ष वाल्मीकिं स यदा मोनिभूता ससस्मार त्वामेव जगदम्बिकां तदा चकार सिद्धान्तं तद्वद्वरेण मुनीश्वरः स प्राप निर्मलां ज्ञानं प्रमादध्वंसकारणं पुराणसूत्रं श्रुत्वा स व्यासः कृष्णकलोद्भवा त्वां शिशेवे च दध्यौ तं शतवर्षं च पुष्करे तदा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तदा वेदविभागं च पुराणानि चकारः यदा महेन्द्रे पप्रक्ष तत्त्वज्ञानं शिवः शिवं क्षणं त्वामेव संचिन्त्य तस्यै ज्ञानं ददौ विभु पप्रक्ष शब्दशास्त्रं च महेन्द्रस्य च बृहस्पतिं दिव्यं वर्षसहस्रं च स त्वां दध्यौ च पुष्करे
तदा त्वत्तो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च यैः शिष्यायैरधितं मुनीश्वरैः ते च त्वां परिसंचिन्त्य प्रवर्तन्ते सुरेश्वरी त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यैश्च सुरैश्चापि ब्रह्मविष्णुशिवादिभिः जडीभूतः सहस्रास्यः पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोद च मुहुर्मुहुः तदा ज्योतिस्वरूपा सा तेनादृष्टाप्युवाच्यतं सुकवीन्द्रो भवेत्युक्त्वा वैकुण्ठं च जगामः महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठेत् स पण्डितश्च मेधावी सुकविश्च भवेद्ध्रुवम् श्री सरस्वती स्तोत्रम संपूर्णम्।